मित्राणि नमो वा। अद्यास्माकं प्रसारण्या नविष्ठे कोशसत्रे विराजन्ते आचार्या राधावल्लभास्त्रिपाठिनः। भारतस्य मध्यदेशे जाता, मध्ये सभं प्रथमं संख्याता, विश्वस्मिन् विश्वे विख्याता, सरस्वती त्राता आचार्या राधावल्लभास्त्रिपाठिनः अस्माकं प्रसारणीम् अलङ्कुर्वन्तीति महते सौभाग्याय कल्पते। सौभाग्यनूपुरम् अभिनवकाव्यालङ्कारसूत्रं कविचरितामृतम् अभिनवशुकसारिका संसरणं ताण्डवम् अनुवादशास्त्रं रूमी पंचदशी इत्यादीनां संस्कृतग्रन्थानां हिन्द्याः आङ्ग्ल्याश्च नैकेषां ग्रन्थानां कर्तॄन् इमान् आचार्यान् कः संस्कृतज्ञः संस्कृतप्रियो वा न परिचिनोति। आचार्यवर्याः स्वागतं वः, स्वस्ति वः। नमो नमः, धन्योऽस्मि। अपि कुशलं? सर्वथा कुशलं। भवादृशानां विपश्चिदपश्चिमानां दर्शनं प्राप्य सर्वथा सौभाग्यश्रीः समेधते मदीया। भवन्तः आनन्दमूर्तयः सन्ति। भवन्तं विलोक्य महान् आनन्दः अनुभूयते। धन्योऽस्मि। एवम् अपि तपो वर्धते, अपि स्वाध्यायो वर्धते। सर्वथा समेधते। स्वाध्यायोऽपि स्वाध्याय एव जीवनं। स्वाध्यायं विना तु अस्तित्वैव नास्ति मदीया इति अहं मन्ये। स्वाध्यायान् मा प्रमदः इति यद् सत्यम् ऋषीणाम् आचार्याणां वचनं तन्मया ऊरीक्रियते। अवन्त्याः का वार्ता? अवन्त्याः का कथा? अवन्ती सर्वथा अवन्ती वर्तते अस्मान्। विशाला वर्तते, उज्जयिनी वर्तते, सर्वथा उत्कर्षेण जयति। तत्र अद्युज्जयिनी निवासे सति महाकालदर्शनस्य सौभाग्यं प्राप्यते। क्षिप्रावातः स्पृशति गात्राणि इति आनन्दः अनुभूयते। प्राचीना नगरी वर्तते, तीर्थस्थली वर्तते, तत्र शुचिता पावनता अद्यापि अनुभूयते इति सर्वथा तत्र हृद्यं निर्वध्यं च अहं मन्ये। अपि इदानीं शैत्यं बाधते लोकान् तत्र? हाँ, प्रश्नमिमं श्रुत्वा पद्यमेकं स्मरामि, तदेव पठामि। भट्टलक्ष्मीधरः महाकविः वर्तते। तस्य चक्रपाणिविजयमहाकाव्यम् अत्यन्तमेव समृद्धं महाकाव्यं वर्तते। दशमशतके तस्य सुभाषितान्यपि बहूनि सन्ति। एकस्मिन् सुभाषिते तेन शिशिरर्तौ शैत्यस्य वर्णनं कृतं। ग्रामसमाजे कीदृशं शैत्यं बाधते। कंपन्ते कपयो भृशं जडकृशं गोजाविकं ग्लायति। श्वाचुल्लीकुहरोदरं क्षणमपि क्षिप्तोऽपि नैवोज्झति। शीतार्तिव्यसनातुरः पुनरयं दीनो जनः कूर्मवत्। स्वान्यङ्गानि शरीर एव हि निजे निह्नोतु माकाङ्क्षति। कपयः भृशं कंपन्ते, गावः अजाश्च ग्लायन्तः सन्ति। श्वा यः कुक्कुरः रात्रौ या चुल्ली प्रज्वालिता तस्य अवशिष्टे भस्मनि कथंचित् कुहरे प्रविश्य सुप्तः। प्रातः जनाः तं निष्कासयन्ति। असौ मुहुर्मुहुः ताडितोपि तस्मात् घर्म भस्म समूहात् नैव निर्गच्छति। शीतार्ति व्यसनातुरः पुनरयं दीनो जनः कूर्मवत्। शीतार्ति व्यसनातुराः ये दीनजनाः सन्ति ते स्वानि अंगानि संकोच्य कूर्मवत् स्वकीये शरीरे एव तानि सर्वाणि अंगानि प्रवेशयितुं चेष्टमानः सन्ति इति एतादृशं वर्णनं तेन भट्टलक्ष्मीधरेण कथं शैत्यं प्रसरति सर्वत्र इति वर्णनं कृतं। तो तदेव उज्जयिन्याम् उषित्वा स्मर्यते। अतएव एतत् पद्यं मया श्रावितम्। पद्यमिदं श्रुत्वा मयापि शैत्यम् अनुभूयते। अत्र तु मुम्बापुर्यां शरदेव प्रवर्तते। तथा नास्ति। अत्र तु घर्मः बाधते अथवा ग्रीष्मः प्रसरति शैत्ये। यथा गोकर्णे ग्रीष्मर्तुः प्रवर्तते। अस्तु, आरभ्यताम्। आरभ्येत। का नाम संस्कृता वाक्? अपि इयं दैवी वाक्, मानुषी वाक्, उताहो दैवमानुषी। अवेस्ता भाषायाः अध्ययनेन ज्ञायते यत् वैदिकी वाणी, वैदिकी भाषा जनभाषा आसीत्। तर्हि किमर्थम् इयं वाणी दैवी वाक् इत्यभिधीयते? यथा प्रतिपादितमस्ति, संस्कृतं नाम दैवी वाक् अन्वाख्याता महर्षिभिः।
किमर्थं संस्कृतमेव दैवी वागित्यभिधीयते? भवद्भिः त्रयः विकल्पाः सूचिताः। संस्कृतं नाम देवी वाक् अथवा उताहो मानुषी वाक् अथवा दैवमानुषी वाक्। तृतीयं विकल्पम् अहम् ऊरीकरोमि। इयं दैवमानुषी वाक् वर्तते। तत्रापि वैदिकं संस्कृतम् एतच्च लौकिकं संस्कृतम् इति विभाजनम् अहं तथा नैव स्वीकरोमि यथा आधुनिकाः स्वीकुर्वन्ति। संस्कृतं तु संस्कृतं, भाषा तु एकैव वर्तते। तत्र स्वरप्रक्रिया वर्तते, अत्र स्वरप्रक्रिया नास्ति इति कृत्वा तत्र सा एव भाषा वर्तते। यदि वैदिकं संस्कृतं देवी वाक् वर्तते तर्हि तथैव लौकिकं संस्कृतमपि देवी वाक् भवति। यथा वैदिकं संस्कृतं लौकिकी वाक् वर्तते, यतोहि जनसमाजे तस्याः व्यवहारः भवति स्म, तथैव लौकिकं संस्कृतमपि भाषा इति कथ्यते। भाषा व्यवहृते इति पतञ्जलिः सूचयति। जनसमाजे अस्याः व्यवहारः भवति। कश्चन सूतोपि संस्कृतं वदति इति संवादाः पतञ्जलिना महाभाष्ये प्रदत्ताः। जनसमाजे यद् लौकिकं संस्कृतम् अभिधीयते, कदा लौकिकं संस्कृतम् इति अभिधानं रूढम् अभवत् इति अहं न जानामि। यथा लोके वेदे च इति पतञ्जलिः प्रोवाच। हाँ, तत्र वर्तते, किन्तु एतद् लौकिकं संस्कृतं पृथक् वर्तते, एतच्च वैदिकं संस्कृतम् अन्या भाषा इति एतादृशी तत्र बुद्धिः नास्ति। प्राचीनकाले अस्माकं पूर्वजेषु एकैव भाषा वर्तते, सैव देवी वाक्, सैव मानुषी वाक्। यदा मन्त्रात्मिका भवति, यदा ऋषयः मन्त्राणां दर्शनं कुर्वन्ति, तत्र देवताः सन्ति, मन्त्रेषु राजन्ते देवताः विराजन्ते, ते देवताः अवतरन्ति, तदा तु सा सैव वाणी देववाणी भवति। यदा च समाजे तस्याः व्यवहारः भवति, तदा सैव लौकिकी वाणी भवति। अतएव कापि भाषा देववाणी कथं भवति, कथं च लौकिकी भाषा भवति इति प्रश्नः विचारणीयः। संस्कृतमेव देववाक् कथं जाता इति प्रश्नः यदा विचार्येत, तदा संस्कृते तादृशी काचन शक्तिः उत्पादिता। सहजमेव सामर्थ्यं तादृशं संस्कृतभाषायां समागतं, यस्मात् सा देववाणी इति पदम् आरुरोह। एकं तु कारणं वर्तते यत् ऋषयः ये मन्त्रद्रष्टारः, ये मन्त्राः द्रष्टाः, तेषाम् इयं वाणी आसीत्, तत्र दैवतत्त्वं स्वतः संस्कृते संश्लिष्टम्। अन्यच्च पाणिनिना यद् व्याकरणं प्रणीतं, तेन संस्कृते तादृशं सामर्थ्यं समागतं यद् यथा अमराः निर्जराः देवाः चिदृशा विबुधाः सुराः इति अमरकोशे यद् देवानां संज्ञाः सूचिताः सन्ति, देवाः अमराः सन्ति, अजराः सन्ति, तथैव इयं संस्कृतभाषा अपि अजरा अमरा च सञ्जाता। अस्याः क्षयः कदापि न भवितुं शक्नोति इति एतादृशी शक्तिः पाणिनिव्याकरणस्य कारणात् एतस्यां भाषायाम् आगता। अस्याः क्षरणं कदापि न भवति। सूत्राणि तथा निर्मापितानि, व्याकरणं तथा सुसङ्गठितं जातं यत् तद् व्याकरणं नियमयति, भाषां नियमति, भाषा स्थैर्यम् आपादयति। इयं तादृशी भाषा वर्तते यस्याः स्थिरता कदापि च्युता न भवति। किन्तु पाणिनिना अस्यां भाषायां शाश्वतिकता वर्तेत, स्थिरता वर्तेत, किन्तु परिवर्तनशीलता अपि भवेत् इति तादृश्य व्यवस्था अपि पाणिनिना तथैव तत्र निधापिता। तत्र बहुलं भवति, बहुलं कुत्र कुत्र भवति, चतुर्विधा बहुलं भवति, तत्र नामधातवः भवन्ति। तो नवीनाः शब्दाः कथं निर्माप्येरन् इति व्यवस्थापि एतादृशी विहिता पाणिनिना, यद् अन्यस्यां भाषायां एतादृशी व्यवस्था न भवति। यद् नवीनशब्दानां निर्माणं कथं करणीयम् इति व्याकरणमेव व्यवस्थापयति। अतएव परिवर्तनशीलता अपि भवति, अतएव विकासोऽपि भवति भाषायाः। अतएव पाणिनिमाश्रित्यैव नवीनाः प्रयोगाः सञ्जायन्ते। एवं तो पाणिनिः तादृशः महावैयाकरणः सञ्जातः यद् अन्यासामपि भाषाणां कृते विकासमार्गप्रदर्शकः सञ्जातः। इदानीमपि यद् कृत्रिमबुद्धिमत्ता वर्तते, तत्रापि पाणिनेः उपयोगः कर्तुं शक्यते इति दिक् कदाचित् उन्मीलिता वर्तते। अतएव संस्कृते पाणिनिव्याकरणस्य कारणात् या शक्तिः स्थिरतायाः परिवर्तनशीलतायाश्च उभयविधाया गतिः भाषायां सञ्जाता, सा अन्यस्यां भाषायां नास्ति। अन्या भाषायाः विकसन्ति, तत्र परिवर्तनशीलता भवति, तत्र मौलिकं स्वरूपमेव विनश्यति। 100 वर्षाणि प्राक् यादृशी हिंदी भाषा प्रयुज्यते स्म, तादृशी हिंदी भाषा इदानीं नैव प्रयुज्यते। शेक्स्पियरस्य काले यादृशं स्वरूपम् आङ्ग्लभाषायाः अभूत्,
तादृशम् इदानीं न वर्तते। मया आङ्ग्लसाहित्यस्य अध्ययनं कृतम्। आङ्ग्लसाहित्यं मम एकः विषयः स्नातककक्षासु आसीत्। तत्र चासर् इति कविः कश्चन निर्धारितः। तत्र एकमपि वाक्यं आङ्ग्लभाषायां लिखितमिति न प्रतीयते। का इयं भाषा इति पठित्वा अहम् आङ्ग्लभाषां जानामि, किन्तु इयं कीदृशी भाषा, इयं तु आङ्ग्लभाषा नास्ति इति पठित्वा प्रतिभाति। तो 14 शतके यादृशम् आङ्ग्लभाषायाः रूपम् आसीत् तद्रूपं तु सर्वथा परिवर्तितं। संस्कृतस्य यद्रूपं वैदिककाले आसीत्, अग्निः पूर्वेभिः ऋषिभिः ईड्यो नूतनैरितः, केवलं तृतीया विभक्तिः तत्र पूर्वैः इत्यस्य स्थाने पूर्वेभिः जातम्, अन्यथा तु सैव भाषा वर्तते या अस्माभिः इदानीम् उच्चार्यते, इदानीं यां भाषां वयं व्यवहरामः। अतएव संस्कृतं परसहस्रं समाभ्यः तादृशमेव वर्तते, किन्तु परिवर्तनशीलमपि वर्तते। ततो हि परसहस्रं शब्दाः नवीनाः समागताः, नवीनाः आभाणकाः तत्र आगताः, नवीनाः प्रयोगाः भवन्ति। अतएव संस्कृतस्य यादृशं माहात्म्यं वर्तते, तत्र स्थिरता, शाश्वतिकता, भाषायाः स्थैर्यं, तथैव परिवर्तनशीलत्वम् उभयमपि यथा सुसंश्लिष्टतया व्यवस्थापितं। तस्मात् कारणात् देवानाम् इव संस्कृतस्य गतिर् अजरामरवत् वर्तते और संस्कृतस्य विकासशीलता अपि वर्तते। अतएव संस्कृतस्य देवमानुषत्वम् अस्माभिः मन्तव्यम्। इयं देवी वागपि वर्तते, लौकिकी वागपि वर्तते। अतएव अत्र गजलकाव्यानि लिख्यन्ते, अत्र नवीनं साहित्यं लिख्यते। वयं स्वयं संस्कृतेन वार्तालापं कुर्मः, यथा भवान् वदति संस्कृतं, भवता तु संस्कृतं तथा न कक्षासु पाठशालासु अधीतं, किन्तु भवान् एतादृशम् उज्ज्वलं संस्कृतं वदति, रमणीयं संस्कृतं वदति, अहमपि यथा कथञ्चित् संस्कृतेन व्यवहरामि। तो संस्कृतस्य एतादृशा अयं महिमा वर्तते यत् लोकभाषात् रूपेणापि अस्य व्यवहारः स्वैरं भवति। ये जनाः कथयन्ति यत् संस्कृतम् इदानीं लोकभाषा नास्ति, तेपि भ्रान्ताः सन्ति। लोकभाषात्वेन अस्य वयं लोकभाषाम् एनां कारयिष्यामः इति प्रतिज्ञा तैः नैव करणीया। लोकभाषा तु इयं वर्तते। यदा राधावल्लभः संस्कृतं वदति, नित्यानन्दशास्त्री स्वैरं संस्कृतं वदति, परसहस्रं जनाः संस्कृतं स्वैरं वदन्ति, तर्हि लोकभाषा वर्तते। एतादृशमेव संस्कृतस्य रूपं वर्तते। किन्तु यद् स्थैर्यं वर्तते संस्कृतस्य, यद् शास्त्रीयं रूपं वर्तते, यद् पाणिनिना व्यवस्थापितं रूपं वर्तते, तदपि अस्माभिः स्वीक्रियते। तद् अस्वीकृत्य संस्कृतस्य संस्कृतत्वं न स्यात्। लोकभाषारूपेण कामं व्यवहारः भवतु, किन्तु यत् शास्त्रीयं स्वरूपं पाणिनिना व्यवस्थापितं वर्तते तदपि सहैव तिष्ठेत् इति केवलं मम कथनं वर्तते। अन्यथा तु संस्कृतं देवी वागपि वर्तते।